नमो नमः मित्राणि, अहं अधुना प्रदत्तस्य विषयः गुणः पूजास्थानं, गुणेषु न च वयः न च लिङ्गः, अर्थात् गुणः एव पूज्यन्ते, गुणप्रसङ्गे वयः न दृश्यते। अहं तस्मिन्नेव विषये किमपि वक्तुकामः एकेन उत्तमेन श्लोकेन, यथा एकोऽपि गुणमान् पुत्रः निर्गुणैकिं सतैरपि, एकोऽपि गुणमान् पुत्रो निर्गुणैः किं सतैः अपि, एकश्चन्द्रो जगतचक्षुः न क्षत्रे किं प्रयोजनम्। एकः अपि गुणवान् पुत्रः, एकैः अपि गुणवान् पुत्रः, एकः पुत्रः चेत् गुणवान् भवेत्, सः शताधिकेभ्यः पुत्रेभ्यः उत्तमोत्तमः अस्ति इति भावः। अर्थात् पुत्रः गुणवान् भवेत्, पुत्री अपि गुणवती भवेत्। एकः यथा एकः चन्द्रः आकाशे उदयनेव सर्वत्र प्रकाशं विकिरति, सर्वे पृथिव्याः पृथिव्यां सर्वे प्रकाशिताः भवन्ति, तथैव एकेन पुत्रेण परिवारः प्रकाशितः भवति, परिवारस्य परिचयः एव समाजे भवति। यथा अबुल् कलां महोदयः भूतपूर्व APJ अबुल् कलां महोदयः भूतपूर्व राष्ट्रपति, मिसैल् मेन् आफ् इण्डिया, एतैः पादे किं न कृतं, दरिद्रपरिवारात् एव आगतः, अद्यापि तस्य क्षुद्रं गृहं सङ्ग्रहालयरूपेण एव प्रयुज्यते। तस्मादेव आगत्य स्वकीयैः गुणैः एव तमिळ्नाडुप्रदेशम् एव उच्चैः कारितम्। यदा तस्य एव वैशिष्ट्यं, गुणस्य एव, अत्र परिवारस्य स्थितिः का, तस्य गणना न एव क्रियते। डाक्टर् राधाकृष्णन् अपि भवान् पश्यतु कथं तिरुतानि इत्यत्र जन्म नीत्वा तमिळ्नाडु इत्यस्य नाम उच्चैः कृतवान्, उच्चैः कृतं। सर्वे एव गुणैः एव पूज्य, सर्वे एव गुणैः पूज्यन्ते, गुणानाम् आदरः भवति, तत्र जन्म न दृश्यते, तत्र गुणः एव विचार्यते, लिङ्गं न दृश्यते, तर्हि वयः अपि तत्र न दृश्यते। कति जनाः आसन्, परन्तु एतेषु एव कतिपय नेतारः एव चकासन्ते इत्यर्थः। एकोऽपि गुणवान् पुत्रो निर्गुणैकिं सतैरपि, निर्गुणानां गुणहीनानां पुत्राणाम् आदरः न भवति। यथा सहस्रं सहस्रं ताराः नक्षत्राणि सन्ति, परन्तु तेषाम् आलोकैः अस्माकम् अत्र पृथिव्यां न एव, तेषाम् आलोकैः पृथिव्याम् अत्र न एव कोऽपि लाभः भवति। तेषाम् आलोकैः क्षुद्रालोकैः सन्तु भवन्तु सन्तु ते अतिप्रकाशपुञ्जाः, परन्तु तेषां प्रकाशपुञ्जानां दूरे स्थिता स्थितस्य कारणात् एव, दूरे स्थितस्य कारणात् एव किमपि अस्माकं लाभः न भवति। अस्तु, तर्हि केवलं ज्ञानवन्तः जनाः अपि सन्तु नाम, परन्तु तेषां ज्ञानस्य प्रयोगः यदि न भवति तर्हि ते तद् ज्ञानम् एव निरर्थकम् इति अहं मन्ये। यथा एव नक्षत्राणां
अधिकम अधिका शक्ति वर्तते अधिकः प्रकाशः भवति परन्तु दूरे स्थितानां नक्षत्राणां अत्र कोऽपि कार्यः न सिद्ध्यति यथा इत्थमेव दूरे स्थितानां विदुषां व्यवहारात् दूरे स्थितानां विदुषां ज्ञानेन को लाभः पश्यन्तु चन्द्रः यः सूर्यस्य आलोकेन आलोकितः तस्य आलोकेन एव वयं रात्रौ एव उष्णताम् अनुभवामः शीतलताङ्गेव अनुभवामः आलोकेन एव वयं सर्वे एव प्रकाशिताः सर्वं चन्द्रालोके कः रमितुं न इच्छति कः भ्रमितुं न इच्छति कः मित्रैः वार्तालापं कर्तुं न इच्छति कः परिवारेण सह छदौ भवनस्य छदोपरि उपविश्य वार्तालापं कर्तुं न इच्छति कः बालकः पाठस्य संस्मरणं न करोति छदोपरि एवं सर्वं भवति अत्र एव गुणानां प्राधान्यं भवति एतदर्थम् अहं पुनः वदामि श्लोकम् एकोऽपि गुणवान् पुत्रो निर्गुणैः किं सतैरपि हे कश्चन्द्रो जगच्चक्षु नक्षत्रैः किं प्रयोजनं जगत् चक्षुः एकः यथा एकः चन्द्रः तारेषु सहस्रेषु तारेषु एव चकासते तथैव एकः पुत्रः एव मूर्ख सहस्रेषु मूर्खपुत्रेषु एव चकासते मूर्खपुत्राणाम् आदरः न भवति गुणीपुत्रस्य आदरः भवति अतः सर्वे एव गुणिनः भवेयुः गुणानाम् एव विकसनं करणीयं गुणः एव यथा वस्तूनः विपरीतदिशायां छाया स्वतः आगच्छति तथैव गुणाः एव स्वतः उद्भवन्ति प्रयासेन प्रयासः करणीयः लज्जा त्यक्तव्या अयमेव भावः नमो नमः।